सीतकुञ्जिकास्तोत्रं शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डीचापशुभो भवेत् न कवचं नार्गलास्तोत्रं तिलकं न रहस्यकं न ना सूक्तं नापि ध्यानं च न न्यासो न च वाचनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यन्तरं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन निरीव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकम् पाठमात्रेण सिद्ध्येत कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्र ॐ ऐं ब्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लों होम क्लीं जोषाज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वलं ऐं ब्रीं क्लीं चामुण्डायै विच्चे ज्वलाहं सं लं शं पट् स्वाहा इति मन्त्र नमस्ते रुद्ररूपिणि नमस्ते मधुमर्दिणि नम कैटबहारिणे नमस्ते मैशार्दिनी नमस्ते शुम्भहन्त्रे च निशुंबासुरघातिनि जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारि सृष्टिरूपायङ्कारी प्रतिपालिका क्लीङ्कारि कामरूपिन्ने बीजरूपे नमोस्तु ते चामुण्डाचण्डघाती च ऐकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्र पिणी धां धीं धूं धुर्जटेया पत्नीं वां वीं भूं वागदीश्वरी क्रां क्रीं क्रूं का देवी शां शीं शुं मे शुभं कुरु हूं हूं हुङ्काररूपिणे जं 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 बनादिनी ब्रां ब्रीं भ्रीं भैरवी भद्रे भवान्ने ते नमो नमः अं कं चं टं तं पं यं शं विं दुं ऐं विं हं शं दिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वतीपूर्णा कां कीं खीं खूं खेचरीतथा शां श्रीं सुप्तशती देव्यामन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्र मन्त्रजागरति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकाया देवी न सप्तसती पठेत न तस्य जायते सिद्धिरन्ये रोदनं यता इति श्री रुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रं सम्पूर्णम् ॐ तस्स